अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुष्ठानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्तं चिन्मयः त्वमानन्दमयस्तं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तो तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं नेहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यम् त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यम् त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्वरो गणानां पूर्वमुच्चार्य गणानां सदनन्तरम् अनुस्वारपरतरः अर्धेन्दुरसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारोपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारसान्त्यरूपम् बिन्दुरुत्तररूपम् नादसन्धानम् संहिता सन्धिः शैषा गणेशविद्या गणकऋषिः निरुतगायत्री छन्दः श्रीमहागणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं गगनं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुगमनं देवं जगत्कारणमच्युतम् आविर्भूतं दशस्यातो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो भ्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु नमोदनीकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवल्लभमूर्तये नमः समापीयान् भवति
सङ्गमनेन साधयेत् अनेन गणपतिमभिषिञ्चति सवाग्निर्भवति चतुर्थ्यामनस्नं जपति स विद्यावान् भवति इति अथर्वणवाक्यम् ब्रह्माद्यावरणं विद्यान्वेति कदाचनेति यो दुर्वाङ्गुरैर्जलति स वै श्रवणोपमो भवति यो लालैर्जलति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण जलति समाञ्छितफलमवाप्नोति यस्माद्यसमिद्भिर्जलति स सर्वं लभते स सर्वं लभते अष्टो ब्राह्मणान् सम्यग् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महाद्याम् प्रतिमासन्निधौ आगत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्योपनिषदः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्ति